वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये अष्टमाह्निके अचः परस्मिन् पूर्वविधौ इति सूत्रस्थाः आश्रीयमाणायां प्रकृतौ स्थानिवत् आहोस्वित् अविशेषेण स्थानिवत् इत्यादयः अंशाः तथा नपदान्तद्विर्वचनपरे इति सूत्रस्य व्याख्यानं पाठयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति यत्र विधौ स्थाने आश्रीयते तस्मिन् कर्तव्ये स्थानिवद् भवति, आहोस्वित् अविशेषेण इति पक्षद्वयं वर्तते। तत्र अविशेषेण अर्थात् स्थानिनि आश्रीयमाने अनाश्रीयमाने वा स्थानिवद् भवति इति प्रथमः पक्षः विचारितः। इदानीम् उच्यते अस्तु तर्हि आश्रीयमाणायां प्रकृतौ, नाम यत्र विधौ स्थाने आश्रीयते तत्र कर्तव्ये एव अजादेशः स्थानिवद् भवति इति। तदानीं कतिचन दोषाः आपतन्ति। निराज्य समाज्य अत्र जग्ध्यादेशः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति। द्वितीयः अंशः यणादेशे यकारस्य उकारस्य लोपः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। ये त्वं प्राप्नोति अनुनासिक आत्वं प्राप्नोति तेषामपि प्रतिषेधः वक्तव्यः। अयं द्वितीयः अंशः। तृतीयः अंशः यदि आश्रीयमाणायां प्रकृतौ स्थानिवत् इत्युच्यते रायात्वप्रतिषेधः। रायि आशाम् अत्र रायोहलि आत्वं प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। दीर्घे यलोप प्रतिषेधः ततः अतो दीर्घे यलोपः वक्तव्यः। यलोपः दीर्घे यलोप प्रतिषेधः एवं अतो दीर्घे यलोपवचनम्। एते दोषाः उक्ताः। तेषां परिहारः उक्तः। चतुर्थः अंशः सर्वेषाम् एष परिहारः इति। निराज्य अजग्ध्यादेशः वारणीयः। एतादृशाः दोषाः उक्ताः तत्र सर्वेषाम् एष परिहारः इति। नाम विधिमात्रे स्थानिवत् इति। पञ्चमः अंशः अथवा पुनरस्तु अविशेषेण इति। अविशेषेण स्थानिनि आश्रीयमाणे अथवा अनाश्रीयमाणे इति। तदनन्तरं नपदान्तद्विर्वचन इति सूत्रस्य व्याख्यानम् उक्तं। तत्र पदान्तविधिं प्रति न स्थानिवत्। यदि पदान्तविधिं प्रति स्थानिवत्वं निषिध्यते तर्हि वेतस्वान् वेतस् तस्यापि तत्रापि स्थानिवत्व निषेधात् शांत पदत्वेन ऋत्वं प्राप्नोति।
तत्र महान् विचारः प्रवृत्तः। अन्तिमः अंशः विधिशब्दः कर्मसाधनः भावसाधनो वा इति। विधानं विधिः इत्युक्तौ भावसाधनः, विधीयते इति विधिः इत्युक्तौ कर्मसाधनः। कस्मिन् पक्षे वेतस्वान् इत्यत्र दोषः वार्यते इति। एते अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति। उपोद्घातः अचः परस्मिन् पूर्वविधौ इति सूत्रव्याख्यानं किल प्रचलति। तत्र पक्षद्वयमस्ति, अविशेषेण अथवा स्थानिनि आश्रीयमाणे इति। द्वितीयः पक्षः विव्रियते अविशेषेण इत्युक्तौ कतिचन दोषाः पूर्वमुक्ताः। इदानीं द्वितीयः पक्षः आश्रीयते। अस्तु तर्हि आश्रीयमानायां प्रकृतौ इति। यदि यत्र विधौ स्थानी आश्रीयते तत्रैव स्थानिवद्भावः इत्युक्तौ अस्मिन् पक्षेपि कतिचन दोषाः आगच्छन्ति। कुत्र? जग्ध्यादिषु आदेशप्रतिषेधः समाज्य निराज्य समाज्य अदधातोः निजन्तात् क्त्वा प्रत्ययः ल्यबादेशः। तत्र आद् इत्यस्य एकदेशविकृतमनन्यवत् अद्रूपत्वेन अदो जग्धिः जग्ध्यादेशः प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः। एवं यनादेशे यलोपः वायुवोः यनादेशः कृतः तत्र आश्रीयमानायां प्रकृतौ स्थानिवत्वम् इत्युक्तं। वायुवोः लोपोयोर्वलि इति यलोपः प्राप्नोति। एवं उलोपः उकारस्य लोपः कुत्र? अकुर्वि आशां तत्र उलोपः प्राप्नोति। एवं युलोप ईत्व अलुनि आशां तत्र ईत्वं प्राप्नोति। ईहल्यघोः अनुनासिक आत्वम् अजज्ञि आशां यनादेशे अनुनासिकात्वं प्राप्नोति, तेषां प्रतिषेधः वक्तव्यः। रायात्वप्रतिषेधः रायि आशां रायोहलि आत्वं प्राप्नोति। दीर्घे यलोपप्रतिषेधः सौर्ये तत्र दीर्घानन्तरं शौच दीर्घानन्तरं किं प्राप्नोति? सूर्यतिष्य यलोपः प्राप्नोति। ततः अतो दीर्घे यलोपवचनं यलोपः वक्तव्यः इति एते दोषाः प्रदर्शिताः। अन्यः अंशः विधिमात्रे स्थानिवत् प्रागुक्ताः दोषाः परिह्रियन्ते। कथं? विधिग्रहणस्य एतत् प्रयोजनं भवति विधिमात्रे स्थानिवत्, नाम स्वाश्रयं कार्यं न भवति इति। स्थानिनि आश्रीयमाने स्थानिनि अनाश्रीयमाने च स्थानिवत्वं प्रवर्तते इति। एवं रीत्या प्रागुक्ताः दोषाः वारिताः। तदनन्तरमुक्तम् अविशेषेण स्थानिवत्वेऽपि न दोषः इति। अविशेषेण भवतु स्थानिनि आश्रीयमाने अनाश्रीयमाने च स्थानिवत्वेऽपि दोषो नास्ति इति ते प्रागुक्ताः दोषाः परिहृताः। ततः
न पदान्तसूत्रस्य व्याख्यानं कृतं। तत्र पदान्तविधौ स्थानिवत्वं न भवति इत्युक्तं। यदि पदान्तविधौ स्थानिवत्वं निषिध्यते तर्हि वेतस्वान् वेतस ड्मतु प्रत्ययः वेतस्व मत् मकारस्य बकारः वेतस्वत् तत्र वेतस वेतस् पदान्तत्वेन ऋत्वं प्राप्नोति। तत्र कथं भसंज्ञा बाधिका भवति? एवं रीत्या तत्र महान् विचारः तदंशे प्रवृत्तः। तत्सर्वं पाठ्यांशे प्रचलति। अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः स्थानिवद् भवति। कदा स्थानिवद् भवति? पूर्वस्य विधौ कर्तव्ये इति वर्तते। नाम पूर्वस्य यत् कार्यं प्रवर्तते तदानीमेव स्थानिवत्वं विधीयते। तत्र संशयः भवति, पूर्वत्र यत् कार्यमित्युक्तं किल तद्विधायकं यत् शास्त्रं वर्तते तत्र स्थानिनि आश्रीयमाणे स्थानिवत्वं प्रवर्तते वा स्थानिनि आश्रीयमाणे अनाश्रीयमाणे च स्थानिवत्वं प्रवर्तते वा इति पक्षद्वयम्। प्रथमः एकः पक्षः नाम अविशेषेण स्थानिवत् इति पक्षः पूर्वम् उपपादितः। तत्र पक्षे दोषाः अपि उक्ताः। गुरुसंज्ञा न सिद्ध्येत् श्लेष्मघ्न पित्तघ्न गुरुसंज्ञा न सिद्ध्येत् एवं घ्नन्ति घत्वं न सिद्ध्येत्। एतादृशाः तत्र दोषाः उक्ताः। इदानीं पक्षान्तरम् उच्यते, स्वीक्रियते। अस्तु तर्हि आश्रीयमाणायां प्रकृतौ इति। अर्थात् गृह्यमानेषु स्थानिषु स्थानिवद्भावः इति। यत्र विधौ स्थानी आश्रीयते तस्मिन् कर्तव्ये आदेशः अजादेशः स्थानिवद् भवति इत्युक्तौ अस्मिन् पक्षेपि दोषाः वर्तन्ते। निराद्य समाद्य निर्पूर्वकः अथवा सम्पूर्वः अदधातुः। ततः निच् प्रत्ययः निजन्तात् क्त्वा प्रत्ययः। समासः समासे अनैपूर्वो त्वो ल्यप् ल्यबादेशः। नेरनिटि निलोपः कृतः। समाद्य निराद्य सम् आद् एवं वर्तते। अत्र आद् इत्यस्य एकदेशविकृतमनन्यवत् अद्रूपत्वम् आनीतं तर्हि अदो जग्धिः ल्यप् तिकिति जग्ध्यादेशः प्राप्नोति। निलोपस्य स्थानिवत्वं वक्तुं न शक्यते। कुतः? यत्र विधौ स्थानी आश्रीयते तस्मिन् कर्तव्ये आदेशः स्थानिवद् भवति। अत्र स्थानी नाश्रितः। कुत्र? अदो जग्धिः ल्यप्तिकिति। अतः अत्र जग्ध्यादेशः प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः इति एकः दोषः। अन्यः दोषः उच्यते। कस्मिन् पक्षे? गृह्यमानेषु स्थानिषु स्थानिवत्वं स्वीक्रियते इति पक्षे यनादेशे यलोपः उलोपः एत्वम् अनुनासिक आत्वम् एतेषां प्रतिषेधः वक्तव्यः। यनादेशे एकैकस्य एकैकम् उदाहरणं पश्यामः। यनादेशे यलोपस्य प्रतिषेधः वायुवोः। वायुशब्दात् षष्ठीविभक्तौ द्विवचने वोस् प्रत्ययः। वायु वोस् इको यणचि यनादेशः।
वायुवोस् वल्परत्वेन लोपो योर्वलि यलोपः प्राप्नोति। गृह्यमानेषु स्थानिषु स्थानिवद्भावः अतः अत्र स्थानिवत्वं न प्रवर्तते। एवञ्च यलोपस्य प्रतिषेधः वक्तव्यः। ततः उलोपः केन सूत्रेण? ये च अकुर्वि आशाम्। एकम् उदाहरणं पश्यामः। अकुर्वि क्रीधातोः लङ् उत्तमपुरुषैकवचनम् अकुरु इ यणादेशे अकुर्वि। अकुर्वि आशाम् अकुर्व्याशाम् यणादेशः। अत्र अकुर् इ आशाम् इत्यत्र अकुर् अकुर्वि कथं वर्तते? अकुर्वि इति रूपं जातं किल। अकुर्वि आशाम् अकुरु इ अकुर्वि यणादेशः। अकुर्वि आशाम् अकुर्व्याशाम्। अत्र यादिपरत्वेन उकारस्य उप्रत्ययस्य लोपः प्राप्नोति। ये च अनेन सूत्रेण तस्य प्रतिषेधः वक्तव्यः। एवं लूयि धातोः लङि उत्तमपुरुषैकवचने अलुनि श्नाप्रत्ययः अलुना इ श्नाभ्यस्तयोरातः आकारलोपे अलुनि इति रूपम्। अलुनि आशाम् यनादेशः कृतः। अत्र ईहल्यघोः हल्परत्वेन ईत्वं प्राप्नोति। एत्वस्य प्रतिषेधः वक्तव्यः। ततः जनधातोः श्लुविकरणः शपः श्लौ कृते द्वित्वे अभ्यासकार्ये अजन् आ जा जन् द्वित्वं किल। द्वित्वं हलादिशेषः आ जा जन् इ उत्तमपुरुषैकवचनम् आशाम्। तत्र गमहन जन उपधालोपः कृतः। अजज्ञि आशाम् अजज्ञाशाम्। अजज्ञाशाम् इत्यत्र ये विभाषा अनेन सूत्रेण किं प्राप्नोति? अनुनासिक आत्वं प्राप्नोति। तस्य प्रतिषेधः वक्तव्यः। एवं गृह्यमानेषु यदि स्थानिवत्वं तर्हि एते दोषाः आपतन्ति। अन्ये दोषाः उच्यन्ते। गृह्यमानेषु यदि स्थानिवत्वं तत्रैव स्थानिवत्वं तर्हि रायात्वप्रतिषेधः इति। रै शब्दे आत्वस्य रायोहलि रै इत्यस्मात् प्रातिपदिकात् सप्तमी एकवचनं रै इ रायि इति रूपं। रायि आशाम् राय्याशाम् यनादेशः। अत्र रायोहलि हल्परत्वेन आकारः प्रवर्तते। तस्य प्रतिषेधः वक्तव्यः। ततः दीर्घे यलोपप्रतिषेधः वक्तव्यः इति अन्यः अंशः। दीर्घे यलोपप्रतिषेधः यलोपः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। कुत्र? सौर्ये सूर्येण एकदिक्। एकदिक् अनेन सूत्रेण अन्प्रत्यये सौर्यम्। ततः सौर्ये शृङ्गे अत्र स्तः। अत इनि ठनौ इनि प्रत्ययः मत्वर्थीयः इनि प्रत्ययः। सौर्यिन् प्रथमा विभक्तौ एकवचने
सौर्येन सु एवं स्थिते सौच उपधादीर्घे सौर्येन सुलोपः न लोपः सौर्ये इति रूपम्। अत्र सूर्यतिष्य अगस्य मत्स्यानां य उपधायाः यकारस्य उपधात्वेन यलोपः प्राप्नोति। अयमेकः दोषः। ततः अतो दीर्घे यलोपः वक्तव्यः इति। अतो दीर्घे कस्मिन् उदाहरणे? गार्गी गर्गस्य गोत्रापत्यं स्त्री गार्गी गर्गादिभ्यः यञ् यञश्च ङीप् अल्लोपः यलोपः गार्गी इति रूपम्। गार्ग्याः कुत्सितम् अपत्यम् इत्यर्थे अणप्रत्ययः गार्गी अ, ततः भ्यां प्रत्ययः गार्गी आ भ्याम्। एवं स्थिते तत्र पुंवद्भावः। पुंवद्भावे गार्ग्य आ भ्याम् गार्ग्य आ भ्याम् एवं वर्तते। तदनन्तरं सुपिच इति दीर्घे गार्ग्य आ भ्याम्। इदानीम् आपत्यस्य च तद्धिते अनाति अनाति इति प्रसज्य प्रतिषेधः इति धिया आक्षेपं करोति। आकारः परत्वेन वर्तते। हकारलोपानन्तरम् आपत्यस्य च इति यलोपः न प्राप्नोति। अतः यलोपः वक्तव्यः। कस्मिन् पक्षे? गृह्यमानेषु आश्रीयमानायां प्रकृतौ नाम गृह्यमानेषु स्थानिवद् भवति इति पक्षे। गृह्यमानेषु स्थानिवत् इति पक्षे बहवः दोषाः उक्ताः। जग्ध्यादेशः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः। वायुवोः यनादेशे यलोपः प्राप्नोति। अकुर्व्याशाम् उलोपः प्राप्नोति। अलुण्याशाम् तत्र ईत्वं प्राप्नोति। अजज्ञाशाम् अनुनासिक आत्वं प्राप्नोति। एवं रायि आशां राय्याशाम् आत्वं प्राप्नोति। सौर्ये तत्र यलोपः प्राप्नोति तस्य प्रतिषेधो वक्तव्यः। ततः गार्गाभ्यां तत्र यलोपः न प्राप्नोति यलोपवचनं यलोपः भवति इति वक्तव्यम्। एवं रीत्या गृह्यमानेषु स्थानिवद् भवति इति पक्षे बहवः दोषाः उक्ताः। तेषां दोषाणां परिहारः उच्यते। सर्वेषामेष परिहारः। सर्वेषां दोषाणाम् एषः परिहारः। कः परिहारः? विधिग्रहणास्थानिवदेव इति। अचः परस्मिन् पूर्व इति एकः योगः। लुप्तषष्ठ्यन्तं पदम्। ततः विधौ अपरः योगः। पूर्वेणैव सिद्धे अयं योगः नियमाय कल्पते। स्थानिवदेव यदा स्यात् नाम स्वाश्रयं न प्रवर्तते इति। यदि स्वाश्रयस्य प्रवृत्तिः नास्ति तर्हि एते सर्वेपि दोषाः वार्यन्ते। एवमेव अन्योपि विशेषः। स्थानिनि आश्रीयमाणे अनाश्रीयमाणे च स्थानिवत्वं प्रवर्तते विधिमात्रे। तादृश कार्यं ईदृशम् इति तत्र नियमः नास्ति इति दोषाः सर्वेपि वारिताः। ततः उच्यते अर्थात् गृह्यमानेषु स्थानिवद्भावः
इत्युक्तं। तदनन्तरम् उच्यते अथवा पुनरस्तु अविशेषेण, अविशेषेण भवतु। अविशेषेण नाम स्थानिनि आश्रीयमाणे अनाश्रीयमाणे च स्थानिवद् भवति इति। यत्र विधौ पूर्वस्य विधौ स्थानिवत् इत्युक्तं, यत्र विधौ स्थानि आश्रीयते अथवा नाश्रीयते तस्मिन् कर्तव्ये स्थानिवद् भवति इत्युक्तं। तस्मिन् पक्षे दोषाः मुक्ताः किल इत्युक्तौ ते दोषाः परिह्रियन्ते। कथं परिह्रियन्ते इत्युक्तौ लोपयनादेशयोः गुरुविधिः न स्यात् इति किल एकः दोषः प्रदर्शितः। पित्तघ्न श्लेष्मघ्न तत्र स्थानिवत्वे संयोगसंज्ञा न स्यात् तर्हि संयोगपरत्वाभावेन गुरुसंज्ञा अपि न भवेत्। यदि गुरुसंज्ञा न स्यात् तर्हि प्लुतः न सिद्ध्येत्। दध्यश्व पित्तघ्न इति दोषः मुक्तः। तस्य परिहारः उच्यते न वा एष दोषः। कुतः? संयोगस्य अपूर्वविधित्वात्। संयोगः पूर्वपरविधिः भवति। किमुक्तं? पूर्वस्य विधौ कर्तव्ये, परन्तु संयोगः पूर्वपरविधिः, अतः स्थानिवत्वस्य प्रसक्तिः नास्ति। ततः दोषः द्विर्वचनादयश्च प्रतिषेधे वक्तव्याः इति। न पदान्त द्विर्वचनवरे यलोप एते सर्वेपि वक्तव्याः इति। अत्रापि परिहारः उच्यते। अपूर्वतया कथन आवश्यकता नास्ति। द्विर्वचनादयः तत्र सन्त्येव, अतः अयमपि दोषः न। अन्यः दोषः उक्तः लुग्वा दुह दिह लिह तत्र लुग्रहणं कर्तव्यम् इति। अयमपि दोषः वारितः, परिहृतः। कथं परिहृतः इत्युक्तौ अदुह्वहि एतदर्थम् अवश्यं लुगेव वक्तव्यः क्सस्य। एवञ्च अपूर्वतया कथन आवश्यकता नास्ति। अन्यः दोषः हन्तेश्च घत्वं वक्तव्यम् इति किल, घ्नन्ति। अयमपि दोषः परिह्रियते। घ्नन्ति, घ्नन्ति इत्यत्र घ्नन्ति ह न होहन्तेः कुत्वं कर्तव्यं। यदि स्थानिवत्वं तर्हि नपरत्वं वर्तते इति वक्तुं न शक्यते। कुतः? मध्ये व्यवधानात् इति किल दोषः उक्तः। परन्तु उच्यते श्रुतिकृतम् आनन्तर्यमेव नियामकं भवति। स्थानिवत्वेन प्राप्तं यत् तत् नियामकं न भवति। अतः अयमपि दोषः परिहृतः अविशेषेण इति पक्षे। इदानीम् अचः परस्मिन् इति सूत्रस्य व्याख्यानं समाप्तम्। अतिदेशसूत्रद्वयानन्तरम् अतिदेशनिषेधकं सूत्रं वर्तते। अचः परस्मिन् पूर्वविधौ इत्युक्तं परनिमित्तः अजादेशः स्थानिवद् भवति इति। तस्य निषेधः उच्यते। न पदान्तद्विर्वचनवरे यलोपस्वर सवर्णानुस्वार दीर्घजश्चर् विधिषु इति। पदान्त द्विर्वचन वरे यलोप स्वर सवर्ण अनुस्वार दीर्घ जश् चर् एतेषां द्वन्द्व समासः। ततः विधिशब्देन समासः। तत्र पदान्त विधिः द्विर्वचन विधिः वरे यलोप एतेषु
अजादेशः स्थानिवत् न भवति इति। तत्र प्रथमः अंशः पदान्तविधौ, प्रथमः अंशः पदान्तस्य विधौ स्थानिवत्वनिषेधः। पदान्तविधिं प्रति न स्थानिवत् इति वक्तव्यम्। नाम पदान्तस्य विधिः पदान्तविधिः, पदस्य अन्तः पदान्तः, पदान्तस्य विधिः पदान्तविधिः, पदान्तविधौ आदेशः अजादेशः स्थानिवत् न भवति इति। तत्र विधिशब्दः भावसाधनः, पदान्तकर्मक विधाने इत्यर्थः। इदानीं दोषः उच्यते वेतस्वान् इत्यत्र ऋत्वं न प्राप्नोति इति। वेतसाः सन्ति यस्मिन् देशे कुमुदनड वेतसेभ्यः ड्मतुप्, ड्मतुप् प्रत्ययः। वेतसा मत् झयः मकारस्य मकारादेशः टिलोपः वेतसा वेतस्वत् वेतस्वान् इति। अत्र वेतस्वत् पदान्तस्य ऋत्वं क्रियते, नाम ऋत्वसम्पादनद्वारा पदान्तत्वं कस्याः पदसंज्ञायाः। अतः पदसंज्ञायाः पदान्तविधित्वेन न पदान्तद्विर्वचन स्थानिवत्वनिषेधः। तर्हि वेतस् पदं भवति, तर्हि ससजुषोरुः रत्वं प्राप्नोति इति दोषः तत्र आशङ्कितः। एतद्विषये महान् विचारः प्रावृत्तः। भसंज्ञा बाधिका भवति न बाधिका भवति समानाश्रयत्वाभावात्, एवं रीत्या महान् विचारः तत्र कृतः। वेतस्वान् इत्यत्र स्थानिवत्वनिषेधेन वेतस् इत्यस्य पदत्वात् पदान्तस्य सस्य ऋत्वं प्राप्नोति इति किल दोषः उक्तः। कश्चन समादधाति भसंज्ञा अत्र बाधिका भविष्यति। अत्र पदसंज्ञा केन सूत्रेण? स्वादिश्वसर्वनामस्थाने। भसंज्ञा तसौ मत्वर्थे, तेन सूत्रेण भसंज्ञा। इदानीं पदसंज्ञा भसंज्ञा उभयोः प्राप्तयोः आकडारादेका संज्ञा। एवञ्च भसंज्ञया पदसंज्ञायाः बाधः भवति, अतः पदान्तत्वं नास्ति। वेतस्वान् इत्यत्र ऋत्वापत्तिः नास्ति इति कश्चन समाहितवान्। एवं रीत्या समाहिते पुनः कश्चन तत्समाधानं निराचष्टे कथं निराकरोति? वेतस् वेतस पद शब्दस्वरूपद्वयं, कुत्र भसंज्ञा कस्य पदसंज्ञा इति चिन्तनीयम्। भसंज्ञा विषये स्थानिवत्वनिषेधः नास्ति, अतः अकारान्तस्य भसंज्ञा, पदसंज्ञायां स्थानिवत्वनिषेधः इत्युक्तम्। अतः सकारान्तस्य पदसंज्ञा समानाश्रयत्वं नास्ति। तर्हि भसंज्ञया पदसंज्ञायाः बाधः कथम्? साक्षात् परम्परया वा पदान्तविधिप्रापकम् अथवा प्रतिबन्धकं तत्र न पदान्तेति निषेधः
ప్రవర్తతే. పరంపరయా పదాంతకార్య ప్రాపకత్వం అథవా ప్రతిబంధకత్వం పదాంత విధిత్వేన పదాంతద్వారికా గ్రాహ్య. పదాంతద్వారా పదాంతకార్య ప్రాపకత్వం అథవా ప్రతిబంధకత్వం గ్రాహ్యం. ప్రకృతే పదత్వద్వారా రుత్వ సంపాదకత్వేన పదసంజ్ఞాయాః పదాంత విధిత్వేన న పదాంత ఇతి నిషేధः ప్రవర్తతే. భసంజ్ఞా తు తాదృశీ న భవతి అతః న పదాంతేతి నిషేధः భసంజ్ఞా విషయే న ప్రవర్తతే. అతః పదసంజ్ఞాయాం తత్ర న పదాంతేతి నిషేధः సకారాంతస్య పదత్వం. భసంజ్ఞాయాం నిషేధः నాస్తి అకారాంతస్య పదత్వం. సమానాశ్రయత్వం నాస్తి ఇతి. పునః సిద్ధాంత్యేకదేశి సమాదధాతి. పూర్వం కిముక్తం? భసంజ్ఞయా పదసంజ్ఞాయాః బాధః ఇది సిద్ధాంత్యేకదేశినా ఉక్తం. తతః కిముక్తం? సమానాశ్రయత్వం నాస్తి, భసంజ్ఞయా పదసంజ్ఞాయాః బాధః న భవతి ఇతి. ఇదానీం సిద్ధాంత్యేకదేశి కథయతి నను చైవం విజ్ఞాయతే యః సంప్రతిపదాంతః ఇతి. సంప్రతిపదాంతః అత్ర విశేషः వర్తతే. సంప్రతిపదం సంప్రతిపదం సంప్రతిపదస్య అంతః సంప్రతిపదాంతః తస్య విధిః సంప్రతిపదాంత విధిః ఇతి. సంప్రతిపదం సంప్రతిపదం సహ సుప అనేన సూత్రేణ సమాసః. సంప్రతిపదం సంప్రతిపదత్వం యత్ర వర్తతే తస్య తాదృశ పదాంతస్య విధౌ తాదృశ పదాంత విధౌ స్థానివత్వ నిషేధః. ప్రకృతే సంప్రతిపదత్వం సంప్రతిపదత్వం ఇత్యుక్తౌ వేతస్ ఇత్యత్ర స్థానివత్వ నిషేధ ద్వారా పదత్వం సంపాదనీయం. అర్థాత్ సంప్రతిపదత్వం అస్తి వా? నాస్తి. సంప్రతిపదత్వం నాస్తి. కుతః నాస్తి? యది స్థానివత్వ నిషేధః తదానీం తత్ర వేతస్ ఇత్యస్య పదత్వం పదాంతత్వేన రుత్వం ఏతాదృశ క్రమః. ప్రకృతే అర్థాత్ కోవార్థః యత్ర స్థానివత్వ నిషేధం వినా యః పదత్వేన సిద్ధః తస్య అంతవిధౌ నామ చరమావయవే కర్తవ్యే ఇతి. ప్రకృతే తాదృశీ స్థితిః నాస్తి, సంప్రతిపదత్వం నాస్తి. అతః వేతస్వాన్ ఇత్యత్ర స్థానివత్వ నిషేధేన శాంతస్య పదత్వం ఇతి. శాంతస్య పదత్వం వా తత్ర ఏవం వక్తవ్యం. స్థానివత్వ నిషేధేన యః పదత్వేన సిద్ధః తస్య చర్మావయవే కర్తవ్యే స్థానివత్వ నిషేధః. ప్రకృతే
वेतस्वान् संप्रतिपदत्वं नास्ति, अतः स्थानिवत्व निषेधः अपि नास्ति। यदि स्थानिवत्व निषेधः नास्ति तर्हि सान्तस्य पदत्वं नास्ति। यदि सान्तस्य पदत्वं नास्ति तर्हि ऋत्वप्रसङ्गोऽपि नास्ति। ज्ञातं किल? वेतस्वान् इत्यत्र न पदान्तेति निषेधः नास्ति। यदि निषेधः नास्ति तर्हि सान्तस्य पदत्वं नास्ति, नाम स्थानिवत्वं वर्तते। वेतस इत्यस्य पदत्वं न तु वेतस्, अतः ऋत्वप्रसङ्गः नास्ति इति सिद्धान्त्येकदेशिनः समाधानम्। एवं स्थिते पुनः पूर्वपक्षी आक्षिपति। तत्र नाम पूर्वपक्षिणः आशयः अन्यः, सिद्धान्ति एकदेशिनः आशयः अन्यः। सिद्धान्त्येकदेशिनः कः आशयः? सम्प्रतिपदं सम्प्रतिपदं सम्प्रतिपदस्य अन्तः सम्प्रतिपदान्तः इति। अमुम् आशयम् अविज्ञाय पूर्वपक्षी आक्षिपति। नाम पूर्वपक्षिणः आशयः सम्प्रतिपदान्तः, सम्प्रति इत्यस्य पदान्तशब्देन समासः। सम्प्रतिपदान्तः सम्प्रतिपदान्तः, सम्प्रतिपदान्तस्य विधिः सम्प्रतिपदान्तविधिः इति। सः कथयति, आक्षिपति, कर्मसाधनस्य विधिशब्दस्य ग्रहणे एव अयं दोषः वार्यते। कुत्र? वेतस्वान्। भावसाधनस्य ग्रहणे तत्र दोषः न वार्यते इति। सम्प्रतिपदान्तस्य विधिः, विधिः इति कर्मणि अथवा भावे। यदि भावे तर्हि विधानं, सम्प्रतिपदान्तकर्मक विधानं, सम्प्रति पदान्तकर्मक विधानम् इति। पदान्तकर्मकं विधानं, तत्र पदान्तस्य किं वर्तते? पदान्तः इत्युक्तौ पदचरमावयवः। पदचरमावयवत्वं तत्र सिद्धमेव किल, अपूर्वतया नैव क्रियते। अतः सम्प्रति पदान्तकर्मक विधानम् इति भावव्युत्पत्तौ पदचरमावयवस्य सिद्धत्वेन तत्कर्मक विधान वैयर्ध्यम्। अतः भावसाधनत्वपक्षे अयं परिहारः न भवति। अतः सम्प्रति पदान्तस्य स्थाने विधिः इति। विधिः नाम विधेये। सम्प्रति पदान्तस्य स्थाने विधेये। विधिशब्दः कर्मसाधनः इति पक्षे विधिशब्दः कर्मसाधनः इति पक्षे दोषः न वर्तते इति पूर्वपक्षी कथयति। सम्प्रतिपदान्तः इति वर्तते किल, सम्प्रतिपदस्य अन्तः इति सिद्धान्त्येकदेशिनः आशयः। सम्प्रतिपदान्तः सम्प्रतिपदान्तः, सम्प्रतिपदान्तस्य विधिः सम्प्रतिपदान्तविधिः इति पूर्वपक्षिणः आशयः। सम्प्रतिपदान्तविधिः नाम सम्प्रतिपदान्तविधिः। तदानीं पदान्तस्य स्थाने, सम्प्रति पदान्तस्य स्थाने विधेयं किमपि नास्ति। कुतः? स्थानिवत्वनिषेधद्वारा तत्र पदान्तत्वं सम्पादनीयं, तदनन्तरमेव तत्र ऋत्वं प्राप्नोति।
एवञ्च सम्प्रति पदान्तस्य स्थाने विधेयस्य अभावेन निषेधः स्थानिवत्वनिषेधः न प्रवर्तते। स्थानिवत्वात् वेतस् इत्यस्य पदत्वं नास्ति, वेतस इत्येव पदम्। अतः सान्तस्य पदत्वाभावेन ऋत्वापत्तिः नास्ति इति सम्प्रतिपदान्त विधिः इति पक्षे दोषः वारितः। तत्रापि सम्प्रतिपदं सम्प्रतिपदम् इति एकः पक्षः, सम्प्रतिपदान्तः सम्प्रतिपदान्तः इति अन्यः पक्षः। सम्प्रतिपदं सम्प्रतिपदं सम्प्रतिपदस्य अन्तः सम्प्रतिपदान्तः इति सिद्धान्त्येकदेशिनः समाधानं। तत्पक्षे विधिशब्दः भावसाधनपरः, सम्प्रति पदान्तः इति पूर्वपक्षिमते विधिशब्दः कर्मसाधनपरः। अयं भेदः।